मम उपार्तदुर्दक्षिके द्वारा श्री परमेश्वर प्रीत्यर्थम शुभे शोभने मुहूर्ते श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे कैवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमपादे विक्रमशखे बौद्धावतारे जम्बूद्वीपे भरतवर्षे भरतखंडे मेरोर् दक्षिणदिग्भागे विन्ध्यस्तोत्तरदिग्भागे आर्यावर्तेकदेशे अविमुक्तवाराणसी क्षेत्रे असीवर्णयोर्मध्ये आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्ठकविराजिता उत्तरावाहिन्याः भागीरथ्याः पश्चिमतीरे ब्रह्मणाले महामणिकर्णिका क्षेत्रे श्रीविश्वेश्वरात्रयं चित्कोटिपरिवारदेवता गोब्राह्मण हरिहर गुरुशरणसन्निधौ अस्मिन् वर्तमानव्यावहारिकशान्तमानेन श्री विश्वावसुनाम संवत्सरे दक्षिणायने शरदृतौ आस्तिकमासे शुक्लपक्षे नवम्यां गुरु सौम्यवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गुण विशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः अस्य स्वामिनः सर्वशिवगोत्रवती श्रीराजराजेश्वरी पराम्बिका देव्याः अखण्ड महिमानसिद्ध्यर्थम् अखण्ड भोगाभिवृद्ध्यर्थं जन आगमन सिद्ध्यर्थम् अस्ति जवानस्य गोत्रस्य अस्तिजमानस्य गोत्रस्य गौतमस्य गोत्रस्य गजाननामधेयस्य धर्मज्ञाः सौजन्यनामधेयस्याः सिद्धान्तनामधेयस्य श्रीगानामधेयस्याः आयुष्यावृद्ध्यर्थं गौतमस्य गोत्रस्य कुमारनामधेयस्य पृथ्व्यानामधेयस्याः आर्यानामधेयस्य कुटुम्बस्य आयुष्यावृद्ध्यर्थं गौतमस्य गोत्रस्य सञ्जयनामधेयस्य प्रियाङ्कानामधेयस्याः आयुष्यावृद्ध्यर्थं गौतमस्य गोत्रस्य रेखानामधेयस्य गायत्रीनामधेयस्य विहाननामधेयस्य वेदान्तनामधेयस्य आयुष्यावृद्ध्यर्थं गौतमस्य गोत्रस्य अक्षयनामधेयस्य साक्षीनामधेयस्याः विष्णुनामधेयस्य आयुष्यावृद्ध्यर्थं गौतमस्य गोत्रस्य दीनामधेयस्याः अङ्गास्तनबलावाप्त्यर्थं गौतमस्य गोत्रस्य आदित्यनामधेयस्य लक्ष्मीनामधेयस्याः अपरनामधेयस्याः आयुष्यावृद्ध्यर्थं गौतमस्य गोत्रस्य श्रीकान्तनामधेयस्य उदरनामधेयस्य कुटुम्बस्य आयुष्यावृद्ध्यर्थं गौतमस्य गोत्रस्य कमलकान्तनामधेयस्य शान्तमनामधेयस्य प्रशान्तनामधेयस्य आयुष्यावृद्ध्यर्थं गौतमस्य गोत्रस्य सुब्रह्मण्यनामधेयस्य कुसुमनामधेयस्य आयुष्यावृद्ध्यर्थं गौतमस्य गोत्रस्य कृष्णकान्तनामधेयस्य विद्यानामधेयस्याः साक्षीनामधेयस्याः सुदिनामधेयस्याः आयुष्यावृद्ध्यर्थं भारद्वाजगोत्रस्य राजेश्वरीनामधेयस्याः आदित्यश्रवणामधेयस्य नागलक्ष्मीनामधेयस्य तेजस्वीनामधेयस्याः श्रवणनामधेयस्याः साकुमारनामधेयस्य अस्मितानामधेयस्याः आयुष्यावृद्ध्यर्थं श्रीवत्सगोत्रस्य केशववैश्वनाथश्रवणामधेयस्य मीनाक्षीनामधेयस्य श्रवणनामधेयस्याः श्रेणीनामधेयस्य आयुष्यावृद्ध्यर्थं वज्रगोत्रस्य पूर्णमहानामधेयस्य गोपालनामधेयस्य चन्द्रबालनामधेयस्य अंजुबालनामधेयस्य ईश्वरचन्द्रबालनामधेयस्य कुटुम्बस्य आयुष्यावृद्ध्यर्थम् अस्तिजमानस्य गोत्रस्य काश्मीरगोत्रस्य वामनरावनामधेयस्य सुवर्णामधेयस्याः चैतन्यनामधेयस्य श्रीविष्णुनामधेयस्य विशिष्टनामधेयस्य श्रीनिवासनामधेयस्य अपर्णामधेयस्याः श्रीलक्ष्मीनामधेयस्य कपिलसायनामधेयस्य कुटुम्बस्य आयुष्यावृद्ध्यर्थं भारद्वाजस्य गोत्रस्य रमेशकुलकारनामधेयस्य स्वरामधेयस्याः शङ्करनामधेयस्य कृष्णनामधेयस्याः हर्षश्रीपादनामधेयस्य श्रीगानामधेयस्य श्रेष्ठनामधेयस्य साईबाबानामधेयस्य दुर्गानामधेयस्याः श्रुतिनामधेयस्य आयुष्यावृद्ध्यर्थं भारद्वाजस्य गोत्रस्य नागराजनामधेयस्य भवानामधेयस्याः अनाराधेयस्याः आयुष्यावृद्ध्यर्थं भारद्वाजस्य गोत्रस्य विजयनामधेयस्य सौम्यनामधेयस्याः दीपकनामधेयस्य सौर्यनामधेयस्य आयुष्यावृद्ध्यर्थं भारद्वाजस्य गोत्रस्य अजयनामधेयस्य श्वेतनामधेयस्याः तरापीनामधेयस्याः आयुष्यावृद्ध्यर्थं भारद्वाजस्य गोत्रस्य प्रसादनामधेयस्य स्वात्मनामधेयस्याः साईरामनामधेयस्य आयुष्यावृद्ध्यर्थं भारद्वाजस्य गोत्रस्य साईशङ्करनामधेयस्य सुनाकरनामधेयस्य पद्मनामधेयस्याः महादेवस्याः आयुष्यावृद्ध्यर्थं
भार्गवगोत्रस्य मधुकरनामधेयस्य निर्मलानामधेयस्याः कार्तिकनामधेयस्य कौशिकनामधेयस्य आदिश्यावृत्त्यर्थं कौशिकगोत्रस्य चन्द्रमौलिश्रवणामधेयस्य महेश्वरश्रवणामधेयस्य श्रीदेवीनामधेयस्याः श्रीकण्ठानामधेयस्याः शौर्यश्रवणामधेयस्य सेवादेशीगौरीनामधेयस्याः आयुष्यावृत्त्यर्थं गोत्रस्य दिव्यनामधेयस्याः सायत्रिनामधेयस्य कुटुम्बस्य आयुष्यावृत्त्यर्थम् असीमानसगोत्रस्य भारद्वाजगोत्रस्य यशवन्तरावनामधेयस्य वैदानामधेयस्याः दीक्षानामधेयस्याः लक्षणामधेयस्याः आयुष्यावृत्त्यर्थं भारद्वाजगोत्रस्य श्यामरावनामधेयस्य वैदानामधेयस्याः सुजनामधेयस्य अक्षयनामधेयस्य आयुष्यावृत्त्यर्थं शिवस्यगोत्रस्य लक्ष्मीनरसिंहनामधेयस्य निराजत्याः तद्रीनारायणामधेयस्य अद्भुतनामधेयस्याः चन्द्राजनामधेयस्य रामभद्रनामधेयस्य विजयलक्ष्मीनामधेयस्याः नरेशनामधेयस्य दीर्घनामधेयस्याः आयुष्यावृत्त्यर्थम् आत्रेयगोत्रस्य वंशीकृष्णशरणनामधेयस्य वेङ्कटभास्करलक्ष्मीनामधेयस्याः कार्तिकेयवीरभद्रशरणनामधेयस्य अभिरामकुमारनामधेयस्य आयुष्यावृत्त्यर्थं शिवस्यगोत्रस्य वरुणनामधेयस्य सुधनामधेयस्याः अखिलानामधेयस्याः वेङ्कटरामकृष्णशास्त्रनामधेयस्य वेङ्कटसूर्यकृष्णसन्दीपनामधेयस्य लक्ष्मी वेङ्कटनामधेयस्याः कार्तिकमण्डलनामधेयस्य आयुष्यावृत्त्यर्थं कौशिकगोत्रस्य रामशास्त्रीनामधेयस्य सरस्वतीनामधेयस्याः आयुष्यावृत्त्यर्थं कौशिकगोत्रस्य अनन्तश्रीनिवासनामधेयस्य उषारमणीमावधीनामधेयस्याः आयुष्यावृत्त्यर्थं कौशिकगोत्रस्य पृथ्वीनामधेयस्य श्रीअनन्तनामधेयस्य राघवेन्द्रकुमारनामधेयस्य आयुष्यावृत्त्यर्थं गोत्रस्य योगीशङ्करनामधेयस्य सन्ध्या स्वाति हिमा शैलानन्दिता श्रीशरीरारोग्याः आयुष्यावृत्त्यर्थं कार्तिकगोत्रस्य रवीन्द्रनाथनामधेयस्य आयुष्यावृत्त्यर्थं मैत्रगोत्रस्य तारानाथनामधेयस्य नागरजनरञ्जनरोग्याः गिरितरुणामधेयस्य श्रीधरुणामधेयस्य आयुष्यावृत्त्यर्थं गोत्रस्य वंशीकृष्णामधेयस्य शिवभारतीनामधेयस्याः राज्यश्रीहरिणामधेयस्याः सूर्यनामधेयस्याः ब्रह्मव्यवहारेण सम्पूर्णशरीर आरोग्यर्थं श्रीगोत्रस्य शङ्करनामधेयस्य जयललितामधेयस्याः सम्पूर्णशरीर आरोग्यसिद्ध्यर्थं श्रीगोत्रस्य लघुवर्धनामधेयस्य सुजितामधेयस्याः नामधेयस्याः कार्तिकेयनामधेयस्य आयुष्यावृत्त्यर्थं श्रीवासगोत्रस्य चन्द्रगोत्रस्य महेश्वरनामधेयस्य दिशागोत्राः सन्तानयोगितावृत्त्यर्थं मेण्डगोत्रस्य सूर्यप्रकाशनामधेयस्य विजयलक्ष्मीनामधेयस्याः मृतनामधेयस्य विवाहप्रतिबन्धकोषमुक्त्यर्थं अर्धगोत्रस्य करुणाकृष्णकान्तनामधेयस्य लक्ष्मी अन्नपूर्णामधेयस्याः लक्ष्मीनामधेयस्याः उदयनामधेयस्याः आयुष्यावृत्त्यर्थं नागोत्रस्य रमारावनामधेयस्य सन्तोषनामधेयस्याः महेन्द्रनामधेयस्य यशवन्तनामधेयस्य आयुष्यावृत्त्यर्थं नागोत्रस्य सत्यनामधेयस्य गङ्गारामनामधेयस्याः आयुष्यावृत्त्यर्थं नास्करगोत्रस्य वेङ्कटसुभद्रनामधेयस्याः आयुष्यावृत्त्यर्थं गार्गेयगोत्रस्य रत्नकुमारनामधेयस्याः आयुष्यावृत्त्यर्थं मुस्लिमगोत्रस्य श्रीनिवासनामधेयस्य सङ्गीतनामधेयस्याः कार्तिकनामधेयस्य अथनामधेयस्याः युवांशनामधेयस्य ईश्वरनामधेयस्य आयुष्यावृत्त्यर्थं सुनीलगोत्रस्य रविनामधेयस्य वैष्णवनामधेयस्याः विहान्तनामधेयस्य श्रीकृष्णनामधेयस्य आयुष्यावृत्त्यर्थं गोत्रस्य सत्यकृष्णमूर्तिनामधेयस्य श्रेयनामधेयस्याः हेमन्तनामधेयस्य अनुषानामधेयस्याः आद्यकालनामधेयस्याः धियनामधेयस्याः आयुष्यावृत्त्यर्थं विद्यमानस्य तत्तद्गोत्राणां तत्तन्नामधेयानां सकल अस्माकं सहकुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं राजद्वारे राजमुखे सर्वदा दिग्विजय सिद्ध्यर्थं श्री महाकाली महालक्ष्मी महासरस्वती त्रिशक्ति स्वरूपिणी राजराजेश्वरी पराम्बिका देव्याः अनुग्रह सिद्ध्यर्थं श्री
देवी शरण्नवरात्रि महोत्सव अंगत्वेन नवम दिवस प्रातःकाल पंचायतन अभिषेक सहित श्री राजराजेश्वरी सहस्र कुंकुम पूजांच श्री मार्कंडेय पुराण उक्त श्री सप्तशती हवनपूर्वक प्रदोष काल श्री राजराजेश्वरी अष्टोत्तर पूजांच करिष्ये। राजराजेश्वरी परांबिका देव्यै नमः శ్రీమాత్రే నమః అనుకుంటూ లలితా సహస్రం చెప్తున్నారు. ఆ నామాన్ని అనుకుంటూ పూజ చేసిన తర్వాత మీరు పూజ చేసినటువంటి కుంకుమ తీసుకుని వస్తే అక్కడ లోపల ఉన్న శ్రీచక్రం మీద వేస్తారు. అందుకని చెప్పి శ్రీమాత్రే నమః అని భక్తి శ్రద్ధలతో చేసుకోండి. ఇవాళ నవమి, అమ్మవారికి చాలా ఇష్టమైన తిథి. భక్తి శ్రద్ధలతో చేసుకోండి. ఒక్కొక్కరిగా పైకి లేచి పూజ చేసినటువంటి కుంకుమ అమ్మవారి దగ్గరికి తీసుకురండి. తీసుకొస్తే ఒక్కొక్కరిగా రండి. తీసుకొస్తే ఆ శ్రీచక్రం మీద ఆ కుంకుమ పోస్తారు. శ్రీమాత్రే నమః అనుకుంటూ రండి. ముందుగా అమ్మవారికి కవచము, అరకలము, కీలకము, రాత్రి శుద్ధము ఇవన్నీ పారాయణలు అవుతాయండి. చంద్రికాయ నమః అనుకుంటూ ఈ పుష్పాలు పూసుకోండి. नतस्य
చేతిలో నీళ్ళు పోసుకుని విడిచిపెట్టేసి భగవతి సర్వాత్మకే శ్రీ महाकाली महालक्ष्मी महासरस्वती त्रयशक्तिस्वरूपिणी श्री पराम्बदेवता महाभरे समर्पयामि। दिगंबरा दिगंबरा श्रीपादवल्लभा दिगंबरा विश्वेशं माधवं रुण्डिं दण्डपाणिञ्च भैरवं वंदे काशीं गुहां गंगां भवानी मणिकर्णिकाम्। हरि ओम मानव्या आसि गंधर्चकुं शेषनोद्यो समवतता व्यामो मृगेशा लोका तथा लोका सर्वयन्नाद गुरुवे आयिका देवादिन्यमतन्वदं वदन्तो स्यासेता जङ्घे कमय्वा सरतवे सरदास्या संवरिदयते सप्तसमिदाः कृताः देवादित्यं तन्वाना अमृतं गुरुवं वसुमाद्रेण नमयचन्ददेवस्तानि धर्माणि प्रथमान्यासन्नाते हनाकं महिमानः सदन्वत्र पूर्वे साध्याः सन्ति देवाः अन्नपूर्णे सदापूर्णे सकलप्राणवल्लभे ज्ञानवैराग्य सिद्ध्यर्थं विद्यां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः अन्नवास्य भक्तस्य सुदेशो भुवनत्रयः। गंगा माता की जय। कालभैरव महाराज की जय। दंडपाणि महाराज की जय। मृत्युंजय महादेव की जय। काशी अन्नपूर्ण माता की जय। काशी विशालाक्षी माता की जय। राजा राजेश्वरी माता की जय। काशी विशालाक्षी काशी अन्नपूर्ण समेत श्री काशी विश्वनाथ महाराज की जय। अन्नदाता सुखी भव। ओम नमः पार्वती पते हर हर महादेव। పరమ పవిత్రమైన అవంత వారణాక్షి క్షేత్రమందు శ్రీ రాజరాజేశ్వరి అమ్మవారి దివ్య సన్నిధానమందు శ్రీ రాజరాజేశ్వరి చారిటబుల్ ట్రస్ట్ నిత్య అన్నదాన సంస్థ 1-10-20-25 ఆశ్వయుజ మాస శుద్ధ నవమి ఉపరి దశమి బుధవారం గోత్రం గౌతమస తులసి కుటుంబ సభ్యులు తులసి గజానన జోషి గారు తులసి మనోజ్ జోషి గారు 9వ రోజు అమ్మవారు మహిషాసుర మర్దినిగా దర్శన భాగ్యం కల్పిస్తున్న శుభ సమయంలో 11 మంది వేద బ్రాహ్మణ విద్యార్థులకు భోజనము దక్షిణ ఇచ్చి మరియు ఈరోజు యాత్రికులందరికీ భోజన సదుపాయం కల్పించినారు అన్నదాత सुखी बाबा సుఖీ భవ సుఖీ భవ अन्नदाता सुखी बाबा।
विश्वानि नो दुर्गः जातवेदस्सन्धन्ननामातरितातिवर्षे अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूना व्रतनाजितकोसहमानमुग्रमग्निगोहमेम परमात्सधस्थात् परुषति दुर्गानि विश्वाक्षामद्देवो अतिदुहितात्यग्निः रत्नाशिकमेद्यो अध्वरेष समाच्च होता